श्री नरसिंहकवचम्। ईशान्यां पादु भद्रे मे सर्वमङ्गलदायकः संसारपयदः पादु मृत्योर्मृत्युर्निर्केशरी। इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापै प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घायुर्भजायते। यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम्। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरः सम्भूत विषाभरणं परं। ब्रह्मराक्षसयक्षाणां धूरोत्सारणकारणं। भुजे वा पातालभद्रे वा कवचं लिखितं शुभं। करमूले धृतं येन सिद्ध्येयुकर्मसिद्धयः। देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः।